नमो नमः। सर्वेषां कृते बुद्धपूर्णिमा शुभाशयाः। मित्राणि, अद्य आरभ्य अस्माकं मुखपुस्तके अर्थात् फेस्बुक मध्ये सायंकाले 5:30 6:30 संस्कृतभारती आंध्रप्रदेश पक्षतः संस्कृत व्याख्यानमाला इति कार्यक्रमः प्रचलति। अद्य स्वकीयम् आद्यं व्याख्यानं कर्तुम् अत्र समुपस्थितः अस्ति डॉक्टर धूलिपाल शिवरामकृष्ण महोदयः। महोदयस्य परिचयम् अहं करोमि। महोदयः विजयवाड़ नगरस्थ मारिस् स्टेल्ला कलाशालायां संस्कृत विभागाध्यक्षः अस्ति। महोदयः महाभागवते अद्वैतम् इति विषये शोधकार्यं कृतवान् अस्ति। एवमेव आन्ध्रप्रदेशे संस्कृतलेखानां विषये अपि संस्कृतशिलालेखानां विषये अपि विशेष परिशोधनं कृतवान् अस्ति। महोदयः बहुविध संस्कृत आंध्र भाषयोः बहुविध सारस्वत कार्यक्रमान् कृतवान् अस्ति। एवं अविभक्त आंध्र प्रदेशस्य SCERT मध्ये पाठ्यपुस्तक रचयितृषु अन्यतमः अस्ति। महोदयः अद्य बुद्धस्य वैशिष्ट्यम् इति विषये अस्मान् बोधयति। सर्वेषां कृते स्वागतं। जयतु संस्कृतम्। सर्वेषां संस्कृतज्ञानां संस्कृत अनुरागिणां संस्कृत भारती मुखपुस्तक दर्शकानां सर्वेषां नमस्कृत्य बुद्धपूर्णिमा अवसरे सर्वेषां शुभाशयाः समर्प्य किञ्चिदिव गौतमबुद्धः संस्कृतम् इति विषये निवेदयितुम् इच्छामि। यस्येदं सकलामलेन्दुकिरणप्रख्यैर्यशोभिर्जगत् व्याप्तं यश्च महाकृपा परवशश्चक्रे हितं देहिनां वीर्योत्कर्षवशान्न दुष्करशतैः खिन्नो जगद्भूतये यो युक्तो विनिवृत्तदोषगहनो बुद्धाय तस्मै नमः इति भिक्षोः स्थविर अश्वघोषस्य बुद्धस्तुतिपरः श्लोकः। अनेन ज्ञायते यत् बुद्धस्य यशोभिः जगत् सर्वं व्याप्तं। देहिनां दुष्करशतैः सः खिन्नः वीर्योत्कर्षवशात् न, अपितु महाकृपापरवशः तेषां हितं चक्रे सः जगद्भूतये युक्तः, सः विनिवृत्तदोषगहनः, अतः तस्मै बुद्धाय नमः इति तं स्तौति सः त्रिदण्डमालाख्यग्रन्थकारः स्थविर अश्वघोषः। अनेन बुद्धस्य स्वरूपम् अस्माभिः ज्ञातं। नाम बुद्धस्य यशः सर्वत्र व्याप्तं। सः कृपापरवशः। कथं तस्य कृपा समागता? देहिनां दुःखं दृष्ट्वा सः कृपापरवशः भूत्वा खिन्नः जगद्भूतये सः तप आचरितवान्, तेषां कृते मार्गप्रदर्शनं कृतवान्। एवं तस्य स्तुतिः वर्तते। संस्कृत अध्ययनरतैः सर्वैः सम्यक् विज्ञाते अमरकोशे ग्रन्थकारः अमरसिंहः बुद्धस्य नाम पर्यायवाचकानि सर्वज्ञः सुगतो बुद्धो धर्मराजस्तथागतः समन्तभद्रो भगवान् मारजित् लोकजित् जिनः षडभिज्ञो दशबलो अद्वयवादी विनायकः मुनीन्द्रः श्रीघनः शास्ता मुनिः शाक्यमुनिस्तुयः स शाक्यसिंहः सर्वार्थसिद्धः शौद्धोदनिश्च सः गौतमश्च अर्कबन्धुश्च मायादेवी सुतश्च सः इति स्वर्ग देवदानव नाम पर्यायवाचक कथन समनन्तरं ब्रह्मविष्णुवादीनां नाम्नां पूर्वमेव
परमादरेण कथितवान्। नाम्नामेतेषाम् अर्थपर्यालोचनेन बुद्धः कीदृशः इति तस्य महत्त्वं कियदिति अनुमातुं शक्यते। तन्नाम्नां व्याख्यानं नात्रास्माभिः क्रियते। अस्माभिः विचारणीयस्य विषयस्य समयः अपेक्षते। अस्तु, तादृशस्य गौतमबुद्धस्य सम्बन्धिनि पर्वणि अर्थात् तज्जन्मतिथौ न केवलं तत् तेन बोधिं प्राप्ते दिवसे न तावदेव तन्निर्वाणदिवसे बुद्धजयन्ती इत्येतदेव उच्चरन्तो वयं तन्माहात्म्यं तत्सम्बन्धिसंस्कृतवाङ्मयं च अधिकृत्य विचारयामः। गौतमबुद्धेन किमपि न रचितं, तेन उपदिष्टम्। अनुयायिनां कृते कस्यां भाषायाम् उपदिष्टम् इत्युक्ते संस्कृतभाषायाम् उपदिष्टं वा इति न ज्ञायते अस्माभिः। परन्तु तस्य उपदेशसर्वस्वं पालीभाषायां प्राकृतभाषासु च तत्र सङ्गृहीतमस्ति। अधिकतया पालीभाषायामेव वर्तते। तस्य उपदेशसर्वस्वं सम्यक् क्रोडीकृत्य सङ्कलय्य सुक्त विनय अभिधम्म इति पिटकत्रयरूपेण तदनुयायिभिः तत्सर्वं परिष्कृतं वर्तते, पालीभाषायां वर्तते। अस्माभिः इदानीं गौतमबुद्धः संस्कृतम् इति विषये अस्माभिः विचारणीयमस्ति। गौतमबुद्धः क्रिस्तोः पूर्वम् 28,500 ज्ञानोदयं प्राप्य बोधिं प्राप्य, बोधि इत्युच्यते, बुद्धपदवीं प्राप्तः। ततः सारनाथनामके वाराणस्याः समीपे तत्र भिक्षुभ्यः उपदेशं प्रदाय धर्मचक्रं प्रवर्तयामास। आयुषः 80तमे वर्षे मल्लगणतन्त्रस्य राजधान्यां कुशीनगरे निर्वाणं प्राप्तः। नाम तस्य ज्ञानोदयविषयः अस्माभिः उक्तः। अनन्तरं तेन धर्मचक्रप्रवर्तनं कृतमिति, अनन्तरं तस्य निर्वाणविषये एतत् विषयत्रयम् अस्माभिः उक्तम्। एतस्य गौतमबुद्धस्य जन्म, बुद्धत्वप्राप्तिः, निर्वाणं च निर्याणं च न निर्वाणम् इत्युच्यते, तदेव निर्याणं भवतु निर्वाणं भवतु, तस्य देहत्यागसमयः अपि तिस्रोऽपि घटनाः वैशाखपूर्णिमायामेव जाता इति महत् कुतूहलावहमस्ति। बुद्धपूर्णिमायामेव अन्यस्य कस्यापि महापुरुषस्य एवं नास्ति। भारतीयेषु महापुरुषेषु अन्यतमः अयं गौतमबुद्धः वैशाखपूर्णिमायामेव जन्म प्राप्तवान्, वैशाखपूर्णिमायामेव बोधिं प्राप्तवान्, वैशाखपूर्णिमायामेव निर्वाणं च गतवान्, निर्वाणं प्राप्तवान्। अतः वैशाखपूर्णिमा बुद्धपूर्णिमा इति अस्माभिः व्यवह्रियते। तस्मिन् दिने बुद्धस्य स्मरणं, तस्य उपदेशस्मरणम् इत्यादि क्रियते। न केवलं तत्, बुद्धः यथा अन्यः महापुरुषः तथा प्रभावशाली नास्ति, तथा बुद्धः भारतीयेषु महापुरुषेषु प्रभावशाली वर्तते। बुद्धस्य उपदेशं स्वीकर्तुं बुद्धं दैवमिव मन्यमानाः अन्ये वैदेशिकाः बहवः अत्र आगत्य बुद्धोपदेशम् अत्र पठित्वा, अत्र नालन्दायां, तक्षशिलायाम्, अमरावत्याम् एतादृशस्थलेषु तत्र बुद्धोपदेशग्रहणार्थम् आगत्य अत्र भारतीयविज्ञानसर्वस्वं सम्यक् अधीत्य स्वस्वदेशं गत्वा तत्र ग्रन्थनिर्माणादिकं कृत्वा अत्रस्थग्रन्थं सर्वं तत्र स्वीकृत्य तत्र परमपवित्रग्रन्थरूपेण तत् सर्वं संस्थाप्य पूजां कुर्वन्तः आसन्। एवं तत्र श्रीलङ्कायां, भूटानराज्ये, बर्मा इत्युच्यते खलु ब्रह्मदेशे, तत्र चीनदेशे, कोरिया, जपान्, थाईलैण्ड्, वियत्नाम् इत्यादिषु बहुषु देशेषु बुद्धस्य उपदेशं तत्र बहुभिः जनैः, प्रायः सर्वैः जनैः आदृतमस्ति। इदानीमपि बुद्धिस्ट् कण्ट्री इति
तेषां तत्र देशानां नाम भवति। नाम तत्र तत्र राष्ट्रधर्मः भवति। बौद्धधर्मः तत्र राष्ट्रधर्मः वर्तते। यद्यपि अस्माकं देशे तत्र धर्मनिरपेक्ष राष्ट्रमस्ति अस्माकं, परन्तु बहिः भारतात् बहिः बहुत्र देशेषु तत्र बौद्धधर्मः राष्ट्रधर्मः अस्ति। इदानीमपि तत्र राष्ट्रधर्मः अस्ति। अत्रापि अस्माकं देशे अपि भारते यः अस्माकं राष्ट्रध्वजः वर्तते तन्मध्ये बुद्धस्य धर्मचक्रमेव स्थापितमस्ति। अतः वयं भारतीयाः सर्वेपि बुद्धस्य विषये अतीव भक्तिमन्तः स्मः इति सर्वदा अस्माभिः स्मर्तव्यम् अस्ति। अस्तु, बुद्धेन स्वयं किमपि नोक्तम् इति वयं जानीमः। तदनन्तरं तस्य निर्वाण अनन्तरं तस्य अनुयायिनः त्रिवारं तत्र सङ्गीती इत्युच्यते। तत्र श्रावस्त्यां वैशालीनगरे तत्र राजगृहे तत्र ते सर्वे समाविष्टाः। तत्र बुद्धस्य उपदेशं सर्वं तत्र सर्वैः चिर्चितं। तत्सर्वं तत्र ये नेतारः भवन्ति तत्र अनुयायिषु तादृशाः महान्तः विद्वांसः तत्सर्वं सङ्कलय्य त्रिपिटकनिर्माणं कृतवन्तः। तत्तु पालीभाषायां प्राकृतभाषायां च वर्तते। अनन्तरं बहवः तत्सर्वं संस्कृतीकृतवन्तः। बहु भागः तत्र संस्कृतीकृतः वर्तते। ये वैदेशिकाः सन्ति ते अत्रस्थं बौद्धग्रन्थं संस्कृतमयं सर्वं तत्र स्वीकृत्य गत्वा तत्र तत्तद्देशे तत्र स्थापयित्वा इदानीमपि पूजयन्ति। विशिष्य चीनदेशे इदानीमपि ह्युयान्साङ्ग् नाम्ना तत्र पुस्तकालयः वर्तते। तत्र बहवः पाण्डुलिपयः तत्र बह्व्यः पाण्डुलिपयः इदानीमपि तत्र सन्ति। संस्कृतमयाः बौद्धधर्मविषयाः, विशिष्य बौद्धधर्मविषयाः एवं तत्र वर्तते। तत्र अस्माकं बौद्धधर्मस्य प्रभावः इदानीमपि अस्माकं यत् अन्यत् दर्शनं वर्तते, दर्शनानि बहूनि सन्ति भारतदेशे। तत्र दर्शनेषु बौद्धप्रभावः, तत्तद्दर्शनस्य वृद्धिक्रमे बौद्धदर्शनस्य प्रभावः, तत्सर्वं संस्कृतमयं कथमिति तद्विषये अपि वयं विचारयिष्यामः। अस्माकं ये कवयः सन्ति, प्रसिद्धाः सन्ति, विशिष्य तेषु तत्र अन्यतमः तत्र अग्रगण्यः च अश्वघोषः वर्तते। अश्वघोषस्य विषये अस्माभिः किञ्चित् वक्तव्यमस्ति। अश्वघोषः अत्यन्तप्राचीनतमः कविः अस्माकं देशे। तेन बुद्धचरितम् इति संस्कृतभाषायां बुद्धस्य चरितं सर्वं सम्यक् तत्र निर्मितं वर्तते, विरचितं वर्तते। अयम् अश्वघोषः तत्र मगधराज्ञः आस्थाने आसीत्। मगधदेशस्य यः राजा आसीत् तस्य राज्ञः आस्थाने आसीत्। तदानीम् उत्तरभारतस्य शासकः कनिष्कः आसीत्। कनिष्कः एनं तत्र मगधराजानं पराजितवान्। पराजय अनन्तरं किं जातम्, अहं पुनः भवतः राज्यं भवते प्रदास्यामि, तत्र विनिमयः अपेक्षते। यदि भवतः समीपे मगधदेश राज्ञः समीपे किमस्ति, बुद्धस्य भिक्षापात्रं वर्तते, तद् भिक्षापात्रं भवतः आस्थाने यः वर्तते अश्वघोषः कविः, तं च यदि मत्कृते दीयते चेत् अहं तव राज्यं पुनः तव प्रदास्यामि, पुनः भवानेव तत्र राज्यशासनं करोतु इति तेन उक्तं। तदानीं सः किं कृतवान्, अहं तु भिक्षापात्रं, बुद्धस्य यद् भिक्षापात्रम् अस्माकं तत्र अस्माकं समीपे अस्ति तद् अवश्यं दास्यामि, परन्तु अश्वघोषं तु दातुं न इच्छामि, न शक्नोमि। सर्वे मन्त्रिणः सर्वे किमेतत्, बुद्धस्य पात्रं दीयते, अश्वघोषः न दीयते, किमर्थम् अश्वघोष एव दीयतां, बुद्धस्य पात्रं किमर्थं दीयते इति ते उक्तवन्तः। नाम तादृशः अश्वघोषः। अन्ततो गत्वा कनिष्कः अश्वघोषं स्वीकृत्यैव गतवान्। तम् अतीव तत्र आदरेण दृष्टवान्। सः तस्य आस्थाने आसीत्।
तदैव तदा तेन बुद्धचरितम् इत्यादि निर्मितमस्ति। सः योगाचारसम्प्रदाय बौद्धे सम्प्रदायचतुष्टयमस्ति, तत्र योगाचारसम्प्रदायपोषकः वर्तते अश्वघोषः। तेन सम्यक् तत्र बुद्धचरित्रम् उपदेशाश्च वर्णिताः सन्ति। तत्र अस्माभिः एवम् अवश्यं ज्ञातव्यं वर्तते। बहवः विमर्शकाः किं वदन्ति, अश्वघोषकालिदासयोः मध्ये तौल्यं वर्तते, अश्वघोषप्रयोगेषु कालिदासप्रयोगेषु च साम्यमस्ति इति ते वदन्ति। परं तदस्तु नाम परम् अश्वघोषस्य उपरि वाल्मीकेः प्रभावः महान् वर्तते। वाल्मीकिना रामायणे यल्लिखितं रामगुणवर्णनावसरे तत्सर्वं बुद्धविषये अयं तदेव स्वीकृत्य यथा तथं स्वीकृत्य सः बुद्धस्य वर्णनमपि करोति। नाम सः वाल्मीकिप्रभावम् अधिकं सः वहति। वाल्मीकेः प्रभावेणैव सः बुद्धस्य चरितं सः निर्मितवान् इति अस्माभिः ज्ञातुं शक्यते। तत्र अभियुक्तैः लाक्षणिकैः एवमुच्यते, कवेः अल्पापि वाग्वृत्तिः विद्वत्कर्णावतं सति नायको यदि वर्ण्येत लोकोत्तरगुणोत्तरः। नायकः लोकोत्तरगुणोत्तरः भवेत्, तदानीं तत्र यद्यपि कविः अल्पविषयज्ञानवान् भवतु नाम तत्र चिन्ता नास्ति, परन्तु तस्य काव्ये नायकः तु लोकोत्तरगुणोत्तरः भवेत्। यदि लोकोत्तरगुणोत्तरः नायकः भवति तस्य कवितागुणविषये कोऽपि न पश्यति, केवलं तत्र नेतारम् एव ते पश्यन्ति, तस्य गुणविषये एव ते आकृष्टाः भवन्ति। अतः तादृशः नायकः नेता स्वीकर्तव्यः इति तत्र अस्माभिः लक्षणग्रन्थेषु ज्ञायते। तथा रामः तत्र यतोहि तत्र उच्यते, को हि नाम प्रशस्यतमः कविः राघवगुणवर्णनमन्तरेण काव्यं चक्रे कुरुते कर्ता वा इति लक्ष्मणसूरिः इति महान् विद्वान् तत्र रामायणसङ्ग्रहे वदति। तथा रामगुणाकृष्टाः बहवः कवयः रामकथाविषये बहु तत्र लिखितवन्तः। तथैव अयं कविः बुद्धस्यापि लोकोत्तरगुणोत्तरत्वात् बुद्धमेव नेतारं स्वीकृत्य बुद्धचरितं सम्यक् लिखितवान्। परं तत्र किञ्चित् न लभ्यते, किञ्चित् चीनभाषानुवादः वर्तते, एवं तत्र वर्तते। यद्यपि तेन बुद्धचरितं लिखितं, तदेव अस्माकम् इदानीं बुद्धचरितविषये प्रमाणं ग्रन्थमस्ति। अन्यत् अस्माभिः प्रमाणम् इव कथं स्वीकर्तुं शक्यते, यथा रामविषये रामायणं वाल्मीकिना प्रोक्तम् अस्माकं प्रमाणं, तथा बुद्धस्य विषये अश्वघोषेण यन्निर्मितं बुद्धचरितं तदेव अस्माकं प्रमाणमस्ति। तत्र वाल्मीकेः प्रभावः, रामायणस्य प्रभावः, तथा अश्वघोषस्य कालिदासस्य च तत्र साम्यम् एतादि सर्वमपि वर्तते। तत्र तस्य कविताधारा अपि अतीव सः पूर्वं ब्राह्मणः आसीत्, अतः वैदिकधर्मविषयम् अपि सर्वं सम्यक् जानाति। तथा बौद्धधर्मे सः प्रविष्टः इति अस्माभिः ज्ञातव्यं। बौद्धधर्मे अपि तस्य अतीव तत्र ज्ञानमस्ति, अतः तत्र उभयोः मेलनं तत्र अस्माभिः द्रष्टुं शक्यते। न केवलं तत्, सः अन्यदेकं ग्रन्थं संस्कृतभाषायां बौद्धसम्बन्धकाव्यं सौन्दरनन्दम् इति तेन निर्मितमस्ति। तत्र 18 सर्गात्मकः सग्रन्थः, महाकाव्यं। तत्र इक्ष्वाकुवंशस्य राज्ञः नन्दस्य धर्मपरिवर्तनम्, इदानीं कन्वर्षन् इति यदुच्यते, इदानीं वैदिकधर्मात् बौद्धधर्मे सः प्रविष्टः। सुन्दरी इति एका वर्तते, तया सह तत् पाणिग्रहणं तत्सर्वं तत्र कविः वर्णितवान्। तत्र धर्मपरिवर्तनं विशिष्य तेषु दिनेषु धर्मान्तरपरिवर्तनं किमर्थं तत्र आकृष्टाः जनाः इत्युक्ते, तत्र बुद्धोपदेशाः तादृशप्रभावं तत्र जनेषु तत्र तैः प्रदर्शितमस्ति। अतः सः धर्मपरिवर्तनं कृतवान्।
तत्र अश्वघोषस्य कविता अतीव सरला भवति। इदानीम् अस्माभिः सरलभाषा संस्कृतम् इत्युच्यते, तथा तेषु दिनेषु अश्वघोषकाले अपि संस्कृतं सरला आसीत्। इदानीं यथा अस्माभिः सरला इत्युच्यते, कथमस्ति सारल्यं तत्र पश्यामः। ऋतुर्व्यतीतः परिवर्तते पुनः, क्षयं प्रयातः पुनरेति चन्द्रमाः, गतं नैव तु सन्निवर्तते, गतं नैव तु सन्निवर्तते, जलं नदीनां च नृणां च यौवनं, नदीनां जलं नृणां च यौवनं गतं पुनः न निवर्तते, न तु सन्निवर्तते। तत्र नन्दस्य विषये अयं श्लोकः तत्र तेन लिखितः। अनन्तरं नन्दः सन्यासी भूत्वा पुनः अभिमुखः जातः। तदानीं तमुद्दिश्य इदम् उपदेशवाक्यं वर्तते। कृपणं बत यूथलालसो महतो व्याधभयाद्विनिसृतः, प्रविविक्षति वागुरां मृगः चपलो गीतरवेण वञ्चितः। मृगः चपलः गीतरवेण वञ्चितः वागुरां प्रविविक्षति। मृगस्य व्याधात् भीतिर्वर्तते, व्याधात् भीतिः वर्तते, अतः विनिसृतः यूथलालसः, तत् विनिसृतः सः मृगः वागुरां प्रविविक्षति। किमर्थं? तत्र गीतरवेण वञ्चितः। एवमेव गार्हस्थ्ये तत्र आसक्तिर्वर्तते। सन्यासी भूत्वापि पुनः एषः अत्र आगतः इति तत् सम्यक् अतीव सरलतया अश्वघोषेण तत्र सम्यक् सौन्दरनन्दे सरलभाषा तत्र विरचिता अस्ति। अश्वघोषस्य नाटकत्रयमपि संस्कृतभाषायां बौद्धसम्बद्धनाटकत्रयं वर्तते। तत् प्रकाशिताम् अपि नीतं। तत्र द्वयं त्रुटितं विद्यते। शारिपुत्रप्रकरणं 6 अङ्कैः उपेतं वर्तते। तत्र शारिपुत्रस्य बुद्धेन उपदेशः कृतः। सः बुद्धात् उपदेशं उपदेशग्रहणं स्वीकृतवान्। तद्वर्णितं शारिपुत्रप्रकरणम् इति 6 अङ्कोपेते नाटके अश्वघोषेण। एवम् अस्माभिः इदानीमपि अश्वघोषस्य कृतयः बौद्धसम्बद्ध तत्र वाङ्मयम् अस्माभिः उपलभ्यते। अतः गौतमबुद्धः संस्कृतम् इति यदस्माभिः इदानीं विचार्यमाणः विषयः अस्ति, तत्र प्रथमतः अश्वघोषस्य एतत् काव्यद्वयं नाटकत्रयं च। इदानीम् एकं नाटकं परिपूर्णमस्ति, अन्यद्वयं तु त्रुटितमस्ति। अनन्तरम् अस्माकं श्रीहर्षः वर्तते। श्रीहर्षः नाटककारः। सः रत्नावलीं लिखितवान्। कीदृशी सा रत्नावली? समग्रस्य लक्षणग्रन्थस्य उदाहरणरूपः स्वग्रन्थः वर्तते। तत्र नाटकलक्षणस्य समग्रस्यापि तत्र लक्ष्यप्रदर्शनं तत्र लाक्षणिकैः क्रियते खलु। तादृशः महान् वर्तते श्रीहर्षः। श्रीहर्षस्य रत्नावली प्रियदर्शिका नाटिके न नाटकं, तत् नाटकम् एकं तेन लिखितं वर्तते। तत् नागानन्दं नाटकं। तत्र नागानन्दनाटके श्रीहर्षस्य नागानन्दे जीमूतवाहनस्य यशः गीतं वर्तते। पञ्चाङ्कोपनिबद्धे अत्र नाटके पितृसेवारतस्य जीमूतवाहनस्य मलयवत्याम् अनुरागः तत्र वर्णितः अस्ति। सः पितृसेवानिरतः जीमूतवाहनः, सः नेता अस्ति, सः बौद्धधर्मावलम्बी। मलयवती हिन्दूधर्मावलम्बिनी। तस्याम् अस्य बौद्धस्य अनुरागः अस्ति। दयापर्वसेन जीमूतवाहनेन, सः जीमूतवाहनः बुद्धस्य अनुयायी, अतः बुद्धस्य गुणं सः अपि आचरति। तदेव तस्य आदर्शम् अस्ति। अतः तदाचरणे सः सर्वदा सक्तः वर्तते।
दयाप्रवशो भूत्वा जीमूतवाहनः किं कृतवान् शङ्खचूडाख्य नागस्य स्थाने गरुडभोज्यतां समुपकल्पितवान् स्वस्य देहस्य गरुडभोज्यतां समुपकल्पितवान् नाटकेऽस्मिन् बौद्धहिन्दूधर्मयोः अतिमधुरा संसृष्टिः अस्ति केवलं तत्र एकस्मिन्नेव धर्मे विश्वासः तत्पालनं तदेव न अन्यधर्मावलम्बिभिः सह सम्पर्कः तैः सह प्रेमानुरागादि प्रदर्शनं तत्र आत्मसात्करणं परस्पर अनुरागः एतादृशमपि तत्र वर्तते समाजे इति तत् प्रदर्शयितुं श्रीहर्षेण नागानन्दनाटके एतत् सर्वं सम्यक् निरूपितं तत्र नायिका हिन्दूधर्मावलम्बिनी नायकः बौद्धधर्मरतः वर्तते अनन्तरम् अस्माकं शूद्रकस्य मृच्छकटिकं नाटकं वर्तते कीदृशं मृच्छकटिकं नाटकं बहुषु तत्र वैदेशिकभाषासु तत् परिवर्तितमस्ति अनुदितमस्ति तत्र तादृशं नाटकं कुत्रापि केनापि कस्यामपि भाषायाम् एतावत्पर्यन्तं न निर्मितम् इति विमर्शकाः कथयन्ति तत्र मृच्छकटिके तत्र मुख्यकथा वर्तते प्रासङ्गिककथा प्रासङ्गिकम् इतिवृत्तं वर्तते मुख्यं चेत् इतिवृत्तं वर्तते मुख्यम् इतिवृत्तं तत्र वसन्तसेनाचारुदत्तयोः वृत्तम् अनन्तरं प्रासङ्गिकं वृत्तं मदनिकाशर्वेलकयोः वृत्तं तत्र शर्वेलकः बौद्धभिक्षुः अन्ततो गत्वा सः बौद्धभिक्षुः भविष्यति तत्र समाजदशायाः तत्र प्रस्फुटितं चित्रं मृच्छकटिकं प्रकटीकरोति तत्र चैत्यानि विहाराश्च भूयसा निरमीयन्त तस्मिन् काले तत्र शूद्रकेण वर्णिते मृच्छकटिके तत्र चैत्यनिर्माणं विहारनिर्माणं तत्र बहु तत्र तेन सूचितमस्ति न केवलं तत्र चैत्येषु विहारेषु रोगिणां शुश्रूषापि व्यधीयते इदानीं तत्र रोगिणां कृते सेवां कुर्मः इति जनाः वदन्ति तदानीमेव भारतसमाजे भारतदेशे भारतराष्ट्रे अस्माभिः अस्मत्पूर्वतनैः जनैः तत्र चैत्येषु विहारेषु किं क्रियते रोगिणां सेवा तत्र रोगिणः तत्र स्थाप्यन्ते इदानीं क्वारण्टैन् इति एतत् वदन्ति खलु तदानीमपि रोगिणः तत्र स्थाप्यन्ते तेषां तत्र सेवा अपि भवति एतत् सर्वमपि शूद्रकेण वर्णितमस्ति अन्यच्च यद्यपि बौद्धधर्मः सम्पन्नदशः तथापि तत्र दोषाः समाविष्टाः आसन् बौद्धधर्मेपि कथं दोषाः आगताः इत्यपि तत्र चित्रितं वर्तते तत्र मृच्छकटिकनाटके एवं तत्र अस्माकं संस्कृतवाङ्मये अश्वघोषसमये अश्वघोषः श्रीहर्षः शूद्रकः एतादृशः महाकवयः नाटककाराः तत्र बौद्धधर्मविषये श्रद्धालवः सन्ति तैः निर्मिते वाङ्मये तत्र बौद्धधर्मस्य प्रस्तावः बुद्धस्य उपदेशमनुसृत्य तत्र नेतारः नायिकाः तथा कथं तत्र समाजे बौद्धधर्मस्य प्रभावः एतत् सर्वं सम्यक् वर्तते इदानीमपि अस्माभिः तत् पठितुं शक्यते अनन्तरम् अस्माकं बाणभट्टः वर्तते बाणभट्टः कीदृशः बाणोच्छिष्टं जगत्सर्वम् इति अस्माभिः उच्यते खलु तादृशः बाणभट्टः स्वीयग्रन्थे कादम्बरीग्रन्थे तेन लिखितमस्ति एकत्र क्रीस्तोः परं चतुर्थशतके वसुबन्धुना अभिधर्मकोशः इति ग्रन्थः लिखितः वर्तते स ग्रन्थः बाणभट्टेन कादम्बर्यां परामृष्टः किमिति कथमिति शुकैरपि शाक्यशासनकुशलैः कोशं समुपदिशद्भिः शुकैरपि शाक्यशासनकुशलैः कोशं समुपदिशद्भिः इति तत्र तेन सूचितमस्ति एवं बाणभट्टसमयेपि तत्र बौद्धधर्मप्रभावः बुद्धोपदेशस्वीकरणं वर्तते बुद्धोपदेशस्य सर्वत्र तत्र बहुभिः तत्र उपदेशः
प्रचलति स्म। तत्र बुद्धोपदेशवद्भिः बुद्धोपदेशज्ञातृभिः बुद्धोपदेशप्रचारः अपि तत्र क्रियते। तत्सर्वं बाणेनापि तत्र उट्टङ्कितमस्ति। एवं तत्र अनन्तरं बौद्धस्तोत्रसाहित्यं बहु वर्तते। बौद्धधर्मे महायानसम्प्रदायः हीनसम्प्रदायः इति सम्प्रदायद्वयमस्ति। तत्र महायानसम्प्रदाये ज्ञानस्य स्थाने भक्तेः उपयोगः मन्यते। भक्तिः अपेक्षते। ज्ञानम् अधिकमिति बहवः वदन्ति, अवदन्तु नाम, अस्माकं तु भक्तिरिष्टा इति भक्तेः उपयोगः तैः मन्यते। अतः अस्मिन् सम्प्रदाये महायानसम्प्रदाये बहवः ग्रन्थाः प्राप्यन्ते। तत्र शून्यवादप्रतिष्ठापको आचार्य नागार्जुनः भक्तिपूर्णं स्तोत्रसाहित्यम् असृजत्। नागार्जुनः शून्यवादप्रतिष्ठापकः अस्ति। स महान् वर्तते। तत्र तेन माध्यमिकशास्त्रम् इति तत्र महद्ग्रन्थं निर्मितमस्ति, बौद्धग्रन्थं। तेन तत्र स्तोत्रसाहित्यमपि बहु सृष्टं वर्तते। तेन विरचितानां चतुर्णां स्तवानां मध्ये सौभाग्यवशात् निरौपम्यस्तवः अचिन्त्यस्तवश्चेति द्वौ ग्रन्थौ प्राप्तौ मूलसंस्कृतभाषायाम्। एतत् तिबत् भाषातः वा चीनभाषातः वा अनूदितः न, तत्र मूलसंस्कृतभाषायां तेन स्वयं संस्कृतभाषायां लिखितं स्तोत्रद्वयम् अस्माभिः उपलभ्यते। तत्र निरौपम्यस्तवः इति एकः ग्रन्थः, अचिन्त्यस्तवः इति अन्यः ग्रन्थः नागार्जुनस्य। तस्य स्तोत्रयोः भाषा कीदृशी? सः महान् दार्शनिकः वर्तते, महाविद्वान् वर्तते, परन्तु तस्य भाषा अतीव सरला। नाम ये अतीव उत्कृष्टाः विद्वांसः भवन्ति ते कृपालवः भवन्ति। सर्वेषामपि तैः उच्यते यदुच्यते तत् सर्वेषां कृते ते वदन्ति। केवलं तत्र ये उत्तमाः भवन्ति, उत्तमतया ग्रहीतुं शक्ताः, तेषां कृते एव ते न लिखन्ति। ते यल्लिखन्ति तत् सर्वेषां कृते लिखन्ति इति अस्माभिः ज्ञातव्यम्। एता नागार्जुनः कुत्र कीदृशः? अस्मदादयः इदानीन्तनाः कथं सन्ति? एतेषामपि यथा सौलभ्यं भवेत्, यथा सुकरं भवेत्, सुलभग्राह्यं भवेत्, तथा तैः भाषा प्रयुक्ता वर्तते, प्रसादपूर्णा वर्तते। सः एवं लिखति, नामयो नाशुचिः काये न आमयः न अशुचिः काये क्षुतृष्णा संभवो न च त्वया लोकानुवृत्त्यर्थं दर्शिता लौकिकी क्रिया। सः बुद्धं स्तौति, गौतमबुद्धं स्तौति। नामयो नाशुचिः काये क्षुतृष्णा संभवो न च त्वया लोकानुवृत्त्यर्थं दर्शिता लौकिकी क्रिया। एवं बहुभिः भिक्षुभिः संस्कृतभाषायां बहूनि स्तोत्राणि विरचितानि सन्ति। अनन्तरम् अस्माभिः ज्ञातव्यं किम् इत्युक्ते 95 वर्षेभ्यः प्राक् 95 वर्षेभ्यः प्राक् राहुल सांकृत्यायन् महाभागेन बौद्धधर्म अध्ययनार्थं सः बौद्धधर्मे अतीव अनुरक्तः आसीत्। अतः बौद्धधर्म अध्ययनार्थं सिंहळदेशं गतवान्। राहुल सांकृत्यायन् महाभागः सिंहळदेशं गतवान्। तत्र गत्वा किं कृतवान्? अयं गुरुशुश्रूषया विद्या पुष्कलेन धनेन वा अथवा विद्यया विद्या चतुर्थी नोपलभ्यते इति खलु अस्माभिः उच्यते। तत्र गत्वा अयं बौद्धधर्मम् अधीतवान्। तत्र बौद्धभिक्षूणां सविधे अनेन अधीतं। ते संस्कृतं न जानन्ति। बहवः ग्रन्थाः संस्कृतभाषायां सन्ति, बौद्धधर्मप्रतिपादकाः। ते यदि संस्कृतं जानन्ति तत् साक्षात् ग्रहीतुं शक्नुवन्ति, अथवा अनूदितग्रन्थानां साहाय्येनैव ते बौद्धधर्मं जानन्ति स्म। अतः ते प्रार्थितवन्तः राहुल सांकृत्यायन महाभागाः अस्माकं कृते संस्कृतम् अध्यापयन्तु इति।
तत्र भिक्षूणाम् अध्यापनाय पञ्चसङ्ख्याकाः संस्कृतपाठमालाग्रन्थाः तेन निर्मिताः सन्ति राहुलसाङ्कृत्यायन महाभागेन। ततः अस्माभिः बौद्धधर्मस्य परिचयः प्राप्तुं शक्यते। तत्र बहुषु तत्र अमुद्रितेषु तालपत्रग्रन्थेषु अन्यत्र विद्यमानेषु बहुषु तत्र सर्वं बौद्धधर्मं बुद्धस्य उपदेशं बुद्धचरितं सर्वं सङ्कलय्य तेन तत्र निवेश्य वर्णमालाः सम्यक्, यतोहि बौद्धधर्मविषयकं यदि तत्र पाठ्यक्रमे भवति चेत् तेपि आकृष्टाः भवेयुः, अथवा तद्योजयित्वा तेन संस्कृतपाठमालाः निर्मिताः सन्ति, काश्यां मुद्रापिताः। तत्र अस्माभिः बौद्धविषयकं ज्ञानम् अस्माभिः प्राप्तुं शक्यते। बहु तत्र बौद्धसंस्कृतं तद् भिन्नं भवति। यथा वेदे यत् संस्कृतमस्ति, वैदिक संस्कृत वैदिकसंस्कृतम् इत्युच्यते, अभिजातभाषा इति अस्माभिः लौकिकं संस्कृतम् इत्युच्यते, तथा बौद्धसंस्कृतमपि तत्र विलक्षणं भवति। तत् सर्वं तेन प्रदर्शितमस्ति, सम्यक् तैः ज्ञातुं तत्र तेन तत्र तेषां कृते लिखितमस्ति। एवम् अत्र स्तोत्रसाहित्यं वर्तते, महाकाव्यं वर्तते, नाटकं वर्तते, अनन्तरं तत्र बौद्धसम्बन्धी पाठमालाः अपि तैः सम्यक् स्थापितानि लिखितानि सन्ति। एवं तत्र बहु विषयः वर्तते। न केवलं तत्, अस्माभिः ज्ञातव्यम् अन्यत् वर्तते। तत्र राहुलसाङ्कृत्यायनेन पाठमालासु संस्कृतपाठमालासु तत्र निवेशितेषु पाठ्यांशेषु एकं तत्र संस्कृतानुरागिणां कृते मया इदानीम् उपस्थाप्यते। कथमस्ति तत्र बौद्धसंस्कृतम् इति सम्यक् सर्वे भवन्तः सावहिताः सन्ति, अतः भवतां कृते निवेदयितुम् इच्छामि। महामायापि देवी पात्रे तैलम् इव दशमासं कुक्षौ बोधिसत्वं परिधार्य। बोधिसत्वो नाम अत्र बुद्धस्य अवतारपुरुषः। बोधिसत्वः नाम बुद्धः अपि। महामायापि देवी पात्रे तैलम् इव दशमासं कुक्षौ बोधिसत्वं परिधार्य परिपूर्णगर्भा ज्ञातिगृहं गन्तुकामा शुद्धोदनमहाराजाय अवोचत्, इच्छाम्यहं देव स्वकुलस्य देवदहनगरं गन्तुम् इति। देवदहनगरं तस्याः ज्ञातिगृहं। राजा साधु इति स्वीकृत्य कपिलवस्तुतो यावत् देवदहनगरमार्गं समङ्कारयित्वा देवीं सुवर्णशिविकायां निषाद्य अमात्यसहस्रेण महता परिवारेण च प्रेषयामास। कथमस्ति, कथं तत्र भाषा अतीव सरला वर्तते, सर्वैरपि अवगन्तुं तत्र अति सुलभतया अवगन्तुं यत्र यदस्ति सौलभ्यं तादृशं सौलभ्यम् अस्यां भाषायां वर्तते। अतः बौद्धसंस्कृते काठिन्यं नास्ति। उभयोः नगरयोः अन्तरे किल उभयनगरवासिनां लुम्बिनी नाम मङ्गलशालवनं तस्मिन् समये मूलतः आरभ्य यावत् शाखाग्रं सर्वम् एकपालिफुल्लम् अभूत्। अत्र पालीभाषायाः प्रभावः, पालीभाषायां यदस्ति जातककथासु अन्यत्र च तस्य अत्र अनुवादः, भाषान्तरीकरणं, संस्कृतीकरणम् अस्ति। अतः अस्माभिः इदानीं यत् पठ्यते यत् पाठ्यते ततो विलक्षणम् अत्र दृश्यते, ततो वैलक्षण्यं दृश्यते। शाखान्तरेषु च पुष्पान्तरेषु च पञ्चवर्णभ्रमरगणाः नानाप्रकाराश्च शकुनिसङ्घाः मधुरस्वरेण विकूजन्तो विचरन्ति। सकलं लुम्बिनीवनं चित्रलतावनसदृशं महानुभावस्य राज्ञः सुसज्जितापणमण्डलम् इव अभूत्। तद्दृष्ट्वा देव्याः शालवनक्रीडां कर्तुकामता उदपादि। अमात्याः देवीं गृहीत्वा शालवनं प्राविशन्। सा मङ्गलशालामूलं गत्वा शालशाखां ग्रहीतुकामा बभूव। शालशाखा
सुस्वेदितवेत्राग्रमिव देव्या हस्तपथम् उपाजगाम सा हस्तं प्रसार्य शाखां जग्राह तावदेव तस्याः कर्मजवाताः चेलुः अथ अस्याः तिरस्करणीं परिक्षिप्य परिवारजनः परिचक्राम शालशाखां गृहीत्वा स्थीयमानाया एव अस्याः गर्भोत्थानं बभूव तत्क्षणम् एव चत्वारोऽपि शुद्धचित्ताः महाब्राह्मणाः सुवर्णजलम् आदाय सम्प्राप्ताः तेन सुवर्णजालेन बोधिसत्वं सम्प्रगृह्य मातुः पुरतः स्थापयित्वा आत्मना देवी भव महाशाक्यः ते पुत्र उत्पन्नः इति ऊचुः। एवं बोधिसत्वस्य जन्मवृत्तान्तः बुद्धस्य जन्मवृत्तान्तः अत्र निक्षिप्तः अस्ति। बुद्धजयन्ती पर्वदिवसे अस्माभिः बुद्धजन्मवृत्तान्तः कथं तत्र विरचितः इति तत् कथं वा एतत् एषः भागः राहुलसाङ्कृत्यायन महाभागैः तत्र संस्कृतपाठमालायां निक्षिप्तः इत्यपि भवतां कृते मया निवेदितम्। एवं बौद्धसंस्कृतस्य स्वरूपं भवति। अतः तत्र पालीभाषायाः प्रभावः पालीप्राकृतभाषाः तत्र संस्कृतभाषा समकालं संस्कृतात् पूर्वं संस्कृतात् परं तत्र प्रजासु तत्र अधिकतया तत्र स्वीकृताः सन्ति। अनन्तरं संस्कृतस्य तत्स्थाने संस्कृतस्य महत्त्वं ज्ञात्वा सर्वैः संस्कृतानुरागिभिः भूत्वा तत्र संस्कृताध्ययने रतिः प्रदर्शिता वर्तते इति अस्माभिः ज्ञायते एव। अनन्तरम् अधिकम् अस्माभिः ज्ञातव्यं सर्वदा स्मरणीयञ्च यद्वर्तते तदस्माभिः इदानीम् अवहिततया स्वीकरणीयं वर्तते। अस्माभिः इदानीं प्राचीनैः कविभिः यत् संस्कृतभाषायां निबद्धं गौतमबुद्धचरित्रं गौतमबुद्ध उपदेशादिकं तद्विषये यद्वाङ्मयम् उपलभ्यते एतावता यत् प्रसिद्धं वर्तते तद्विषये एव किञ्चिदिव विचारितम्। इतः परं बौद्धदर्शनविषये अस्माभिः किञ्चिदिव ज्ञातव्यं वर्तते। बौद्धदर्शनस्य भागद्वयं धार्मिको भागः दार्शनिकश्च भागः। धार्मिकः भागः दार्शनिकश्च भागः। तत्र धार्मिकभागे आध्यात्मिकतत्त्ववर्णनम् आचारनिरूपणञ्च प्रपञ्चितं कथं वा अस्माभिः वर्तितव्यं। दार्शनिकभागे तु तार्किकदृष्ट्या बौद्धसिद्धान्तस्य सूक्ष्मं विवेचनं प्रस्तुतम्। बौद्धदर्शनस्य प्रधानविषयाः रूप विज्ञान वेदना संज्ञा संस्कारनामक स्कन्धपञ्चकमेव आत्मा। आत्मा नाम किम् इत्युक्ते रूप विज्ञान वेदना संज्ञा संस्कारनाम स्कन्धपञ्चकं तदेव आत्मा न तदन्यः। स्वयं बौद्धानां नैरात्म्यवादः आत्मा नास्ति इति ते वदन्ति। आत्मा अस्तित्ववादिनः न भवन्ति। आत्मा नास्ति इति वदन्ति। नैरात्म्यवादः मिलिन्दप्रश्ने इति वर्तते पालीभाषायां। तत्र मिलिन्दप्रश्ने सम्यक् निरूपितः साधुनिरूपितः। बौद्धानां मते जीवो जगच्च इत्युभयमपि अनित्यं। जीवः अनित्यः जगच्च अनित्यं प्रतिक्षणपरिणामशाली च। प्रतिक्षणं परिणामशाली। यथा दीपशिखा अनुपलं परिणमन्ति एकैव प्रतीयते तथैव जीवाः जगच्च परिणमति। प्रतिक्षणपरिणामिनो हि भावाः प्रतिक्षणं परिणमन्ति। तत्र स्थैर्यं नास्ति। बौद्धदर्शनं मुख्यतया चतुर्था विभज्यते। वैभाषिक सौत्रान्तिक योगाचार माध्यमिक प्रभेदात्। बौद्धदर्शने चतस्रः तत्र शाखाः भवन्ति। वैभाषिक सम्प्रदायः सौत्रान्तिक सम्प्रदायः योगाचार सम्प्रदायः माध्यमिक सम्प्रदायः इति। वैभाषिकाः बाह्यार्थ प्रत्यक्षम् अङ्गीकुर्वन्ति। बाह्यार्थं नाम बाह्यविषये प्रत्यक्षम् अङ्गीकुर्वन्ति। सौत्रान्तिकाः बाह्यार्थम् अनुमेयमाहुः। तत् प्रत्यक्षं नास्ति तत् अनुमेयम् इति वदन्ति। योगाचाराः विज्ञानवादिनः सर्वं विज्ञानम् इति वदन्ति। माध्यमिकाश्च शून्यवादिनः सर्वं शून्यम् इति वदन्ति। सङ्गृहीतः अयमर्थः मानमेयोदयाख्ये ग्रन्थे। मानमेयोदयः केन निर्मितः? मानमेयोदयः इति ग्रन्थः
केरलीयेन नारायणभट्टात्रिणा लिखितः। यः नारायणीयस्य कर्ता वर्तते, नारायणीयम् अतीव प्रसिद्धं केरलेषु, स एव मानमेयोदयग्रन्थकर्ता। तत्र एवं वर्तते, मुख्यो माध्यमिको विवर्तमखिलं शून्यस्य मेने जगत्, योगाचारमते तु सन्ति मतयः तासां विवर्तोऽखिलः, अर्थोऽस्ति क्षणिकः अर्थोऽस्ति क्षणिकः स्वसावनुमितो बुद्ध्येति सौत्रान्तिकः, प्रत्यक्षं क्षणभङ्गुरञ्च सकलं वैभाषिको भाषते। संप्रदायचतुष्टय अनुयायिभिः यदुच्यते तत्सर्वम् एकस्मिन् श्लोके अनेन महानुभावेन तत्र मानमेयोदयाख्ये ग्रन्थे सम्यक् निरूपितमस्ति। तत्र येषु चतुर्षु वैभाषिकाणां हीनयानं सम्प्रदायः, केवलं वैभाषिकाः हीनयानसम्प्रदायरताः वर्तन्ते। त्रयाणाम् अन्येषां महायानं सम्प्रदायः। तत्र वैभाषिकाः संसारनिर्वाणयोः उभयोरपि सत्यत्वं वदन्ति। संसारस्य सत्यत्वं, निर्वाणस्यापि सत्यत्वं। निर्वाणं नाम मोक्षः इत्युच्यते अस्माभिः। माध्यमिकाः ये भवन्ति उभयोरपि असत्यत्वं ते कथयन्ति। सौत्रान्तिकाः संसारस्य सत्यत्वं, निर्वाणस्य पुनः असत्यत्वं वदन्ति। योगाचारास्तु संसारस्य असत्यतां, निर्वाणस्य च सत्यत्वम् आहुः। इदानीम् इतः पूर्वम् अस्माभिः यः महाभागः अश्वघोषः महाकविः अस्माभिः तस्य विषये यस्य विषये अस्माभिः चर्चितं, सः योगाचारसम्प्रदाय अनुयायी। सः तस्य मार्गे किं भवति? संसारो नाम जन्ममरणप्रवाहः, संसरणं नाम सञ्चारशीलता। तत्र संसारस्य असत्यत्वं, निर्वाणस्य च सत्यत्वं। चतुर्था भिन्नोऽयं बौद्धधर्मः सुमहान्तं ग्रन्थराशिं धत्ते। तत्र बहु ग्रन्थाः सन्ति। एवञ्च बौद्धदर्शने त्रीणि रत्नानि सन्ति, रत्नत्रयं वर्तते। शीलं, समाधिः, प्रज्ञा च। अन्ततो गत्वा समस्तस्य बौद्धधर्मस्य रत्नत्रयं, बौद्धदर्शनस्य रत्नत्रयम् अस्माभिः सदा स्मर्तव्यमस्ति। शीलं नाम सदाचारः। समाधिः नाम चित्त ऐकाग्र्यं। प्रज्ञा च, प्रज्ञा नाम तत्र परिष्कृता बुद्धिः। तत्र शास्त्रादि तत्र अध्ययनवशात् गुरूपदेशवतात् संस्कृता या भवति बुद्धिः, सा प्रज्ञा भवति। शीलं, समाधिः, प्रज्ञा, एतत्त्रयं बौद्धदर्शने रत्नत्रयम् उच्यते। अत्र अस्माभिः ज्ञातव्यम् एकं विषयः वर्तते। बुद्धस्य बहवः सिद्धान्ताः उपनिषत्सिद्धान्तेन समानाः सन्ति। नाम भारतदेशे यः कोऽपि दार्शनिकः भवतु, तत्र दार्शनिकेषु स्वस्य सिद्धान्तः भवति, परन्तु सः यथा स्वीयं दर्शनम् उपस्थापयति तस्य उपरि भारतीयदर्शनानां समेषामपि प्रभावः भवति। बुद्धः यदा तत्र पालीभाषायां सुत्त इति उच्यते, सुत्तनिपात इत्यादि, सुत्तपिटक इति वर्तते। तेन यदुक्तं तदा अनन्तरमेव सूत्रम् इति अस्माभिः सूत्रकारैः तत्र बहुषु शास्त्रेषु बुद्धस्य सूत्राणां प्रभावः जनेषु तत्र अधिकतया दृष्टः। अतः बहवः तत्र तदानीन्तनाः विद्वांसः, तत्र दार्शनिकाः, महान्तः ये ऋषयः सन्ति, ते सर्वे सूत्रनिर्माणं कृतवन्तः इति तत्र विमर्शकाः कथयन्ति। गौतमेन न्यायसूत्रं, तत्र कणादमहर्षिणा तत्र वैभाषिकसूत्रं, तत्र कणादेन न वैभाषिकं, वैशेषिकसूत्रम् इत्यादि तत्र सूत्रग्रन्थाः तत्र आरब्धाः समारब्धाः इति उच्यते।
अतः उपनिषत्सिद्धान्ताः तत्र बहवः बौद्धग्रन्थेषु विशिष्य बुद्धेन उपदिष्टेषु तत्र सूक्तेषु सुप्ताख्येषु अस्माभिः द्रष्टुं शक्यते। उदाहरणतया एकं वच्मि, तत्र सामवेदे एवं तैः सम्यक् सामगीयते। हाव् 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 सेतून् स्तर दुस्तरान् सेतून् स्तर अक्रोधेन क्रोधम् इत्यादि तत्र सामवेदे वर्तते। अस्माभिः कथं प्रवर्तितव्यम्, अक्रोधेन क्रोधजयः इत्यादि तत्र वर्णितमस्ति। तदेव यथा तथं स्वीकृत्य बुद्धः उपदिष्टवान्। नाम तत्र यत्र यत् उपादेयं भवति, स्वीकर्तव्यं भवति, तत् स्वीकरणे तेषां तत्र तेषां तत्र सानुकूलः एव भावः वर्तते। तत्र तेषां द्वेषः नास्ति। यस्मिन् धर्मे यद् अस्माभिः स्वीकार्यः भवति तत् वयं स्वीकुर्मः, को विरोधः? तदपि सत्यं खलु। तैः यदुच्यते तत् समीचीनं, तत् सर्वेषामपि अवश्यं तत्र उपादेयमस्ति। अतः तत् स्वीकर्तव्यं, तद् आचरितव्यमस्ति, अतः स्वीकुर्मः। एतादृशी दृष्टिः दार्शनिकेषु वर्तते इत्येव कथयितुम् अहं तद्विषये उक्तवान्। एवञ्च बौद्धदर्शनविषयः एवमस्ति। अन्यच्च इदानीम् अस्माभिः अवश्यं सर्वदा अविस्मर्तव्यं विषयः अस्माभिः मया निवेदयितुम् इष्यते। तत्र अस्माकं वैदिकन्यायशास्त्रं वर्तते। गौतमे महर्षिणा प्रवर्तितम्, अनन्तरं कणादमहर्षिणा च प्रवर्तितं तत्र वैशेषिकं दर्शनं, न्यायदर्शनं वैशेषिकदर्शनं च मिलित्वा इदानीं तर्कशास्त्रम् उच्यते। तत्र न्यायशास्त्रं यद्वर्तते, तर्के कर्कशबुद्धीनां किमसाध्यमतः परम् इति अस्माभिः उच्यते। तर्के कर्कशबुद्धीनां किमसाध्यमतः परं काणादं पाणिनीयञ्च सर्वशास्त्रोपकारकं। न्यायशास्त्रम् एवं वैशेषिकशास्त्रं मिलित्वा न्यायशास्त्रम् इति व्यवहारः भवति। प्रमाणशास्त्रम् इत्युच्यते। न्यायशास्त्रस्य प्रमाणशास्त्रमित्यपि व्यवहारः अस्माभिः उच्यते। तत्र मलिनाथसूरिविषये इदानीं ये भवन्ति महान्तः भवन्ति तेषां विषये पदवाक्यप्रमाणपारावारपारीणाः इत्युच्यते। पदवाक्यप्रमाणपारावारपारीणाः इति। पदं नाम व्याकरणशास्त्रं, वाक्यं नाम मीमांसाशास्त्रं, पूर्वमीमांसाशास्त्रं, प्रमाणं नाम न्यायशास्त्रम्। अत्र प्रमाणशास्त्रं यद्वर्तते न्यायशास्त्रं, कथं न्यायशास्त्रस्य वृद्धिर्जाता तद्विषये अस्माभिः इदानीं विचारणीयं। तत्र न्यायशास्त्रस्य वृद्धिः एवं जाता। प्रथमं गौतमस्य सूत्रं वर्तते। न्यायशास्त्रं नाम किं? पदार्थमीमांसाशास्त्रं। पदार्थं किं, कति पदार्थाः सन्ति, एवम् अनन्तरं प्रमाणशास्त्रमिति तस्यैव व्यवहारः। आधुनिके काले अनन्तरं नवीन्यायं सर्वं प्रमाणशास्त्रं भवति। तत्र प्रमेयस्य विचारः अधिकः न भवति। पूर्वं तु प्रमेयशास्त्रमासीत् न्यायशास्त्रं। तत्र न्यायसूत्रं यद्वर्तते गौतममहर्षिणा प्रणीतं, तदुपरि वात्स्यायनेन वात्स्यायनभाष्यम् इति नाम्ना भाष्यं प्रणीतम्। वात्स्यायनभाष्यस्य उदयकाले वैदिकधर्म बौद्धधर्मयोः सङ्घर्षस्य समयः। वात्स्यायनभाष्यस्य भाष्योदयकालः यः कालः वर्तते, स एव कालः तदानीमेव बौद्धधर्म वैदिकधर्मयोः सङ्घर्षणात्मकः कालः। सङ्घर्षणं नाम कुत्र? तत्र तैः प्रदर्शितासु युक्तिषु, एतैः प्रदर्शितासु युक्तिषु तत्र युक्तिर्वर्तते वा? सा युक्तिः अस्माभिः सा युक्तिः युक्तिर्वा न वा? एवं तत्र वैयक्तिकं तत्र निन्दारोपणं किमपि न क्रियते, द्वेषः न कदापि प्रदर्श्यते। केवलं तत्र तैः यत् प्रस्तुतं तत्र आरोपः, एतत् सम्यक् नास्ति, एतत् समीचीनं नास्ति, एवं वक्तव्यं खलु,
एवम् उच्यते चेत् एतत् अशुद्धमस्ति, अशुद्धं भवति। अतः तथा अनन्तरं किं जातं, तत्र वात्स्यायनभाष्योक्तानां सिद्धान्तानां खण्डनं, दूषणम् अथवा तत्र आरोपणं दिङ्नागनामकेन बौद्धनैयायिकेन स्वकृते प्रमाणसमुच्चयनामके ग्रन्थे कृतम्। तदनन्तरं तेन कृतं वात्स्यायनेन भाष्यं विरचितं, दिङ्नागेन तत्र दूषणं विहितम्। अनन्तरं षष्ठशतकोत्पन्नः उद्योतकरः न्यायवार्तिकं निर्माय दिङ्नागकृत आक्षेपान् मार्जयामास। ततश्च धर्मकीर्तिर्नाम बौद्धनैयायिकः प्रमाणवार्तिकं रचयित्वा उद्योतकरस्य मतं दूषयामास। ततश्च वाचस्पतिमिश्रः न्यायवार्तिकतात्पर्ये तदीयं मतं विस्तारेण गर्हयामास। उदयनाचार्योऽपि न्यायवार्तिकतात्पर्यपरिशुद्धिनामकेन व्याख्याग्रन्थेन वाचस्पतेर्ग्रन्थं परिष्कृतवान्। एवं तत्र क्रमवृद्धिः। अत एव उच्यते मोहं रुणद्धि विमलीकुरुते च बुद्धिं सूते च संस्कृतपदव्यवहारशक्तिं शास्त्रान्तराभ्यसनयोग्यतया युनक्ति तर्कश्रमो न कुरुते मोहं रुणद्धि विमलीकुरुते च बुद्धिं सूते च संस्कृतपदव्यवहारशक्तिं शास्त्रान्तराभ्यसनयोग्यतया युनक्ति तर्कश्रमो न कुरुते कमिहोपकारं। तर्कश्रमः संस्कृतव्यवहारशक्तिमपि अस्माकं ददाति। अतः तर्कशास्त्रश्रमः, तर्कशास्त्रं नाम इदानीं यत् तर्कशास्त्रं पठ्यते, एतत् तर्कशास्त्रस्य यत् मूलमस्ति तत्र तत् तर्कशास्त्रं कथं वृद्धिङ्गता, तत्र गौतमादिभिः यत् वेदप्रामाण्यं स्वीकृत्य यन्निर्मितं तत्र आरोपः बौद्धैः कृतं। पुनः बौद्धस्य दूषणं तिरस्कर्तुं पुनः अत्र अन्यः ग्रन्थः, एवं महती ग्रन्थपरम्परा तत्र निष्पन्ना वर्तते। एवं बौद्धधर्मेण इदानीं ये बौद्धदर्शनेन इदानीं यानि दर्शनानि सन्ति, अस्माकं मीमांसादर्शनं, वेदान्तदर्शनं, न्यायदर्शनं, एतत् सर्वमपि दर्शनं तत्र परिष्कृतरूपेण बौद्धदर्शनप्रभावात् अस्माभिः तत्सर्वं परिष्कृतरूपेण प्राप्यते। अतः बौद्धधर्मेण महान् उपकारः कृतः, बौद्धदर्शनेन महान् उपकारः कृतः। न केवलं तत् अवदानशतकम् इति वर्तते, जातकमालाग्रन्थः इत्यादि वर्तते। एवं तत्र अवदानशतकादिकं तत्र अवदानरूपेण तत्र बहवः ग्रन्थाः सन्ति। एवं जातककथारूपेण बहवः ग्रन्थाः सन्ति। एतत् सर्वं संस्कृतभाषायां बहु तत्र लिखितं वर्तते। न केवलं तत् चीनदेशे अन्यत्र च बहवः ग्रन्थाः संस्कृतभाषायां तत्र इदानीमपि तत्र पाण्डुलिपि आलयेषु, तत्र लिपि संरक्षकालयेषु तत्र स्थापिताः वर्तन्ते। तत्र सारनाथे, अनन्तरं नालन्दायां, सर्वत्र च इदानीं बौद्ध अध्ययनं प्रचलति। बहुत्र तत्र जम्मू विश्वविद्यालये, दिल्ली विश्वविद्यालये, एवञ्च सिक्किम् इत्यत्र बुद्धिस्ट् स्टडीस् इति रूपेण नागार्जुनविश्वविद्यालये बौद्ध अध्ययनकेन्द्रम् इति वर्तते। परन्तु तैः पालीभाषायां वा संस्कृतभाषायां वा बौद्धाध्ययनं क्रियते न वा इति अस्माभिः तत्र न विचारणीयं। तत्र अन्यभाषया तैः किमपि क्रियतां नाम बौद्धधर्मविषये, परन्तु मूलभाषायां संस्कृतभाषायां मूलग्रन्थकारैः यदुक्तं तद् यदि अस्माभिः सम्यक् ज्ञायते चेत् तत् सरलं वर्तते। अतः एतत् सर्वम् अस्माभिः ज्ञात्वा बौद्धसंस्कृतस्य आदरणं कर्तव्यम्। आचार्य ओगेटि परीक्षितशर्माणः ये साम्प्रतं न जीवन्ति, तैः यशोधरा इति महाकाव्यं लिखितं। तत्र समग्रं बुद्धस्य वृत्तं तत्र तैः वर्णितमस्ति। तद्ग्रन्थनिर्माणेन ते मध्यप्रदेशसर्वकारेण पुरस्कृताः। कालिदाससम्मान् तैः प्राप्तं वर्तते। तदेकम् अस्माभिः सर्वैरपि तद्विषये आधुनिकैः निर्मितं बौद्धवाङ्मयं नाम बुद्धचरितं इति वक्तुं शक्यते। न केवलं तत्
इदानीं ये अस्माकं सर्वेषामपि परमादरणीयाः भवन्ति आचार्यसत्यव्रतशास्त्रिणः दिल्ल्यां तत्र ज्ञानपीठपुरस्कृताः सन्ति संस्कृतभाषायां ते एके एव सन्ति तैः बोधिसत्वचरितम् इति तत्र समग्र बौद्धधर्मविषयकं बोधिसत्व अवताराः ये भवन्ति तत् सर्वविषयकमपि बुद्धचरितं सम्यक् तैः तत्र निवेशितं वर्तते तदपि वर्तते इदानीम् एवम् आधुनिकैरपि बौद्धधर्मविषये तत्र महान् आदरः प्रदर्शितः तत्र ग्रन्थजातं निर्मितं तत् सर्वम् अस्माभिः संस्कृतज्ञैः संस्कृतानुरागिभिः अवश्यं सेव्यमिति विज्ञाप्य विरमामि धन्यवादाः।